देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते प्रथम स्कंधे अथ पंचदशो अध्याय। ओम श्री राधा कृष्णाभ्यां नमः। ओम नमो भगवते वासुदेवाय। सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। सब संतन की जय। अपने गुरु माता पिता की जय। सूत उवाच अथ पंचदशो अध्यायः। एवं कृष्ण सखः कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशंकास्पदं रूपं कृष्ण विश्लेषकर्षितः शोकेन शुष्यद्वदनहृत सरोजो हतप्रभः विभुं तमेवानुध्याय अन्नाशक्नोत् प्रतिभाषितुं कृच्छ्रेण संस्तभ्य शुचः पाणिनां मृज्य नेत्रयोः परोक्षेण समुन्नद्य प्रणयोत्कण्ठैकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपं ग्रजमित्याह बाष्पगदगदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मेऽपहृतं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येष मृतकः प्रोच्यते यथा यत् संश्रयाद् द्रुपदगेहमुपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजोहृतं खलु मयाभिहतश्च मत्स्यः सञ्जीकृतेन धनुषाधिगता च कृष्णा यत् सन्निधावहमु खाण्डवमग्नयेदामिन्द्रं च सामरगणं तरसा विजित्य लब्धा सभामयकृतादद्भुत शिल्पमाया दिग्भोहरन् नृपतयो बलिमध्वरेते यत्तेजसा नृपशिरो मखार्थे यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्थे आर्यो अनुजस्तौ गजायुतसत्त्ववीर्यः तेनाहृताः प्रमथनाथं खाय भूपा यन्मोचितास्तदनयन् बलिमध्वरेते क्लिप्त महाभिषेक श्लाघिष्ठचारुकबरं कितवैः सभायाम् स्पृष्टं विकीर्य पदयोः पतिताश्रुमुख्या यस्तत्त्रियोकृत हतेश विमुक्तकेशाः यो नो जुगोपवनमेत्य दुरन्तकृच्छ्राद् दुर्वासशौरिविहितात् अयुताग्रभुग्यः साकान्यशिष्टमुपयुज्य यतस्त्रिलोकीं तृप्तां मंस्तसलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मापितः सगिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाहं मुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणं रातिविधाय देवाः
सेन्द्राः श्रिता यदनुभावितमाजमीढ तेनाह मध्यमुषितः पुरुषेण भूम्ना यद बान्धवः कुरु बलाब्धिम् अनन्तपारम् एको रथेन ततरे अहं तार्यशत्वं प्रत्याहृतं बहु धनं च मया परेषां तेजास्पदं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्ण गुरुशल्यचमूष्पदभ्र राजन्यवर्यरथ मण्डलमण्डिताशु अग्रे चरो मम विभो रथयूथपाना मायुर्मनांसि चादृशा सह ओज आर्छत यद्दोषु मा प्रणिहितं गुरुभीष्मकर्णन् अपतृत्रिगर्तशलसैन्धव बहलिकाद्यैः न अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासम् इवासुराणि सौत्यव्रतः कुमतिनात्मद ईश्वरो मे यत्पादपद्मं भवाय भजन्ति भव्याः मां श्रान्तवाहमरयो रथिनो भुवेष्ठं न प्राहरन् यदनुभावनिरस्तचित्ताः नर्माण्युदाररुचिरस स्मितशोभितानि हे पार्थ हे अर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदयस्पृशानि स्मर्तु लुण्ठति हृदयं मम माधवस्य शय्यासनाटनविकथन भोजनादेः वैक्याद्वयस्य ऋतवान् इति विप्रलब्धः सख्युः सखेव पितृवत् नयस्य सर्वं सेहे महान्महितया कुमतेर्घं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अधवन्युरुक्रं परिग्रहमङ्गरक्षन् गौपेरसद्भिर्बलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथी नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूद सदीशरिक्तं भस्मन् हुतं कुहकराद्धमिवोक्तमूष्यां राजस्त्वयाभिप्रष्टानां सुहृदां न सुहृत्पुरे विप्रशाप विमूढानां निघ्नतां मुष्टिभिर्मिथः वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुः पञ्चावशोषेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौकसां जले यद्वन् महान्तोदन्तिणीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मिथः एवं बलिष्ठैर्दुभिर्महद्भिरितरान् विभुः यदुभिरन्योन्यं भूवारान् सञ्जहारः एवं बलिष्ठैर्दुभिर्महद्भिरितरान् विभुः यदुभिरन्योन्यं भूभारान् सञ्जहारः देशकालार्थयुक्तानि हत्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे श्रुतुवाच
एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीत् विमला मतिः वासुदेवाङ्घ्रध्ययनो ध्यानपरिव्रंहितरंहसा भक्त्या निर्मथिताशेष कषायधिषणोऽर्जुनः गीतं भगवता ज्ञानं यत् तत् संग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः विशोको ब्रह्मसम्पत्त्या सञ्छिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्याद् लिङ्गत्वाद् सम्भवः निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वः पथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रथाप्यनुसृत्य धनञ्जयोदितं नासं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपररां संश्रतेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनैव द्वयं चापि शितुः समं यथा मत्स्यादिरूपाणि धत्ते जह्याद्यथा नटः भूभारः क्षपितो येन जहौ तच्च कलेवरं यदा मुकुन्दो भगवानिमां महीं जहौ स्वतन्वा श्रवणीय सत्कथः तदा हरे वा प्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभान्रतजिह्वहिंसनाद् अधर्मचक्रं गमनाय पर्यधात् स्वराट्पौत्रं विनीनम् आत्मनः सुसमं गुणैः तोयनिव्याह पतिं भूमेरभ्यसिञ्चद्गजाह्वये मथुरायां तथा वज्रं शूरसेनपतिं ततः प्राजापत्यां निरूप्येष्टिम् अग्नीन् प्योदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलबलयादिकं वाचं निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजोहुवेत् त्रित्वे हुत्वात् पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहुवेद ब्रह्माण्ड्यात्ममानमव्यये चिरवासा निराहारो बद्धवाङ्गमुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमाणो निर्गाद शृण्वन्वधिरो यथा उदीचीं प्रविवेशासां गत्पूर्वां महात्मभिः हृदि ब्रह्म परं ध्यायन् नावर्तेत यतो गतः सर्वे तमनुनिर्जगमुर्भ्रातरः कृतनिश्चयाः कलिना धर्ममित्रेण दृष्ट्वा स्पृष्टा प्रजा भुवि ते साधुकृत सर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामाशुर्वैकुण्ठचरणाम्बुजं तद्ध्यानोद्रिक्तया भक्त्या विशुद्धिधिषणाः परे तस्मिन्नारायणपदे एकान्तमतयो गतिम्
अवापुर्दुर्वापां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेनात्मनैव हि विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ द्रौपदी च तदाज्ञाय पतेनामनपेक्षतां वासुदेवे भगवति येकान्तमतिरापतं यः श्रद्धयैतद्भगवत्प्रियाणां पाण्डुः सुतानामिति सम्प्रयाणं शृणोत्यलं स्वस्त्यैनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे पाण्डवस्वर्गारोहणं नाम 15 बोलो वृंदावन बिहारी लाल की जय। अथ 16 सूतवाच ततः परीक्षित द्विवर्यशिक्षया महीं महाभागवतः शशासः यथा हि सूत्यामभिजातकोविदाः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनया पुमें तरस्य तनयाम् उपयेम इरावतीं जनमेजयादिश्च तुरस्तस्यामुत्पादयत् सुतान् आजहाराश्वमेधास्त्रीन् गङ्गायां भूरि दक्षिणान् सारद्वतं गुरुं कृत्वा देवायत्राक्षिगोचराः निजग्राहौ जसा वीरः कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घ्रन्तं गोमिथुनं पदा। शौनकोवाच कस्य हेतुर्निजग्राह कलिं दिग्विजये नृपः नृदेवचिह्नधृक्शूद्र कोऽसौ गां यः पदाहनत् तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथवास्य पदाम्भोजं करन्दलिहां सतां किमन्यैरसदालापैरा युषो यदसदव्ययः क्षुद्रायुषां नृणामङ्गमर्त्यानामृतमिच्छताम् इहो पहुतो भगवान् मृत्युः सामित्रकर्मणि न कश्चिन्म्रियते तावद् यावदास्त इहान्तकः एतदर्थं हि भगवान् आहूतः परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवाचा व्यर्थकर्मभिः। श्रुतवाच यदा परीक्षित कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्तामनति प्रियां ततः सरासनं संयुगसौण्डिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् मृतो रथाश्वद्विपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरान् कुरून् किं पुरुषादीन् वर्षाणि विजित्य जग्रहे बलिं तत्रोपशृण्वानः स्वपूर्वेषां महात्मनां प्रगीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रामम् अश्वत्थाम्नोस्तेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे
तेभ्यः परं सन्तुष्टः प्रीत्युज्जृम्भितलोचनः महाधनानि वशांसि ददौ हरान् महात्मनाः। सारथ्य पार्षद सेवन सख्य दौत्य वीरासनानुगमनस्तवन प्रणामान्। स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोर्भक्तिं करोति नृपतेश्चरणारविन्दे। तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहं नातिदूरे किलाश्चर्यं यदासीत् तन्निबोध मे। धर्मः पदैकेन चरण भिक्षायामुपलभ्य गां पृच्छति श्माश्रुवदनां विवत्सामिव मातरम्। धर्म उवाच कच्चिद् भद्रे नामयमात्मनस्ते भिक्षायासि म्लायते सन्मुखेन आलक्ष्ये भवति मन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मयिकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहुसुरादीन् हृतयज्ञभागान् प्रजा उत श्रृण्मघवत् यौ वर्षति। अरक्ष्यमाणाः स्त्रिय उर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मण्य ब्रह्मण्ये राजकुले कुलाग्रज्ञान। इसी श्लोक को फिर से पढ़ देते हैं। अरक्ष्यमाणाः स्त्रिय उर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मण्ये ब्रह्मण्ये राजकुले कुलाग्रयान्। किं छत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैर्वरोपितानि इतस्ततो वासनपानवासः स्नानव्यवायोन्मुखजीवलोकं। यद्वाम्बते भूरि भरावतार कृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाण विलम्बितानि। इदं ममाचक्षु तवाधिमूलं वसुन्धरे येन विकर्षितासि कालेन वाते बलिना बलीयसा सुरार्चितं किं हृतमम्ब सौभगम्। धरण्योवाच भवान् हि वेद तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भिर्वर्तसे येन पादरलोकसुखावहैः सत्यं शौचं दया क्षान्तिस्त्यागः सन्तोष आर्जवं समोदमस्तपः शाम्यं तितिक्षोपरतिः श्रुतं ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं मार्दवमेव च प्रागल्भ्यं प्रश्रयः शीलं सहयोजो बलं भगः गाम्भीर्यं स्थैर्यं आस्तिक्यं कीर्तिमानो नहङ्कृतिः। एते चान्ये च भगवन्नित्या यत्र महागुणाः प्रार्थ्या
त्वमिच्छद भेर्नवियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं सानुशोचामि भवन्तं चामरोत्तमम् देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यादपाङ्गमोक्ष कामास्तपः संचरन् भगवत्प्रपन्नाः सा श्रीः स्ववासं रविन्दवनं विहाय सा श्रीः स्ववासं रविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः संचरन् भगवत्प्रपन्नाः सा श्रीः स्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रिनत्यरोच उपलभ्य ततो विभूतिं लोकान् समां व्यसृज दुत्स्मयन्तीं तदन्ते यो वै ममातिभरमाशुर्वंशराज्ञाम् अक्षौहिणी शतं पानुददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषु रम्यं बिभ्रदङ्गं का वा सहेत विरहं पुरुषोत्तमस्य प्रेमावलोकरुचिर स्मितबलगुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनां रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेव कथयतोः पृथ्वीधर्मयोस्तदा परीक्षिन्नाम राजर्षि प्राप्तः प्राचीं सरस्वतीम् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पितम्। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्। सुखदेव जी महाराज की जय, व्यास जी महाराज की जय, सब संतों की जय, सब भक्तों की जय, अपने गुरु माता पिता की जय, आज के आनंद की जय। जय जय श्री सीताराम, जय जय श्री राधे, हर हर महादेव। इस श्लोक पढ़ने में जो भी गलतियाँ हो गई हों उसे आप क्षमा करें। राधे राधे कृष्ण।